बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ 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 बीजाक्षरायै विद्महे
तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि
तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः
प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ
बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे
तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः
शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्।
बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ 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 बीजाक्षरायै विद्महे
तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि
तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः
प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ
बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे
तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि तन्नः
तन्नः शक्तिः प्रचोदयात्। ॐ बीजाक्षरायै विद्महे तत्प्रधानायै धीमहि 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 तन्नः शक्तिः प्रचोदयात्।